नमोस्तुते नारायण नमस्तेस्तु नमस्तेस्तु महिमां शरणागतं ताहिमां शरणागतम् अन्यथा शरणं नास्ति अन्यथा शरणं नास्ति त्वमेव शरणं मम त्वमेव शरणं मम कारुण्यभावेन तस्मात् कारुण्यभावेन रक्ष जनार्दन रक्ष जनार्दन प्रार्थनां समर्पयामि। आरोग्यं देहि आरोग्यं देहि ऐश्वर्यम् ऐश्वर्यम् आयुष्यं देहि मे सदा मे सदा विद्यां देहि विद्यां देहि बुद्धिं देहि देहि धनं मे देहि सर्वदा भक्तिं देहि भक्तिं देहि मुक्तिं देहि मुक्तिं मे मुक्तिं मे देहि सर्वदा आयुरारोग्यमैश्वर्यम् आयुरारोग्य ऐश्वर्यं देहि मे परमेश्वर देहि मे परमेश्वर आत्मज्ञानम् वैराग्यं च देहि मे परमेश्वर नित्यशान्तिं नित्यतृप्तिं नित्यसौभाग्यमेव च देहि मे सर्वदा स्वामिन् शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष जनार्दन प्रार्थनां समर्पयामि। पूजां करिष्ये 12 ಒಳ್ಳೆ ಮುಹೂರ್ತ ಸ್ವಾಮೀಜಿ 12 ರಿಂದ 12:30